मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्त कौमुदीयं विरच्यते। अत्र यद्यप्यहं पूर्वं सर्वत्र शाकल्यस्य इति सूत्रस्य उदाहरणे अर्कः ब्रह्मा इत्यस्ति। तत्र उदाहरणद्वयं द्वित्वं न इति। सर्वत्र शाकल्यस्य, सर्वत्र अर्थात् शाकल्यमते यत्र यत्र द्वित्वं प्राप्तं वर्तते तत्र सर्वत्रापि, न केवलम् अनचिचा इति सूत्रेण प्राप्तं द्वित्वम्, अपि च यत्र कुत्रापि द्वित्वं भवति चेत् तत्सर्वमपि न भवति इति वक्ति शाकल्याचार्यः। तथा च अत्र अर्कः ब्रह्मा इत्यत्र केन सूत्रेण प्राप्तम् इति चेत्, यद्यपि तत्रैव वर्तते सूत्रम्, अहं न दृष्टवान्, पुरुषमतिः इति कथ्यते खलु, तद्वत् तत्र अर्कः इत्यस्ति। अर्कः इत्यत्र केन सूत्रेण? अचोरहाभ्यां द्वे इति सूत्रेण। ब्रह्मा इत्यत्रापि अचोरहाभ्यां द्वे इति सूत्रेण द्वित्वं प्राप्तं वर्तते। कुतः? इदानीं पश्यतु, अर्कः इत्यत्र अ इत्यस्ति, आ इत्यनन्तरं रेपः वर्तते, अनन्तरं वर्तते ककारः, तथा च अचपराभ्यां रेपहकाराभ्यां परस्य यरः नाम अकारात् परे विद्यमान रेपः तदुत्तरवर्ती ककारः, तस्य द्वित्वं प्राप्तं वर्तते, तन्निषिध्यते अनेन सूत्रेण। तथा च अर्कः इत्यत्र द्वित्वं न भवति इति। तथैव तद्वदेव ब्रह्मा इत्यत्रापि, ब्रह्मा इत्यत्र एवमेव भवति। कथं? ब्रह्मा इत्यत्र ब्र इत्यत्र रेपोत्तर अकारः, तस्मात् परे हकारः वर्तते। अचोरहाभ्याम् इत्यत्र किं कथयति सः? रेपहकाराभ्यां परस्य इति। एवञ्च हकारात् परे विद्यमानः मकारः वर्तते ब्रह्मा इत्यत्र। तथा च मकारस्य यद्वित्वं प्राप्तं तन्निषिध्यते अनेन सूत्रेण इति कृत्वा तत्रापि द्वित्वं न भवति इत्यभिप्रायः। एवं दीर्घादाचार्याणाम् इति। दीर्घादाचार्याणाम्, आचार्याणाम् इत्युक्ते बहुशः अहम् एवं जाने, आचार्यः इत्युक्ते पाणिनेः आचार्यः इति, पाणिनेः गुरुः इत्यभिप्रायः। कुतः इत्युक्ते गुरोर्नाम न गृह्णीयात् इत्यस्ति शास्त्रं। गुरोः नाम शिष्यः न वक्तव्य, शिष्येण न वक्तव्यम् इत्यस्ति। अतः भवतां गुरोः नाम किम् इत्युक्ते आचार्यः इत्येव कथनीयं। तद्वत् पाणिनिः अपि आचार्याणाम् इति, दीर्घाद् आचार्याणाम्, अस्माकम् आचार्याणां मते द्वित्वं न इति कथयति। अतः दात्रं पात्रम् इत्यत्र अत्रापि केन सूत्रेण? अनचिचा इति सूत्रेण प्राप्तं वर्तते। दात्रम् इत्यत्र, पात्रम् इत्यत्र तद्वित्वं न भवति इत्यभिप्रायः। भवतु नाम। अनन्तरं सूत्रं वर्तते अचोरहाभ्यां द्वे इति। अचोरहाभ्यां द्वे इत्यस्ति सूत्रम्। अत्र यरोनुनासिकः अनुनासिको वा इत्यनेन सूत्रेण यरः इति वा इति च अनुवर्तते। तथा च अत्र अचः इति पञ्चमी विभक्तिः श्रूयते, दिग्योगे पञ्चमी, एवञ्च तस्य अवधिः अपेक्षते। अतः अवधिः कथयति अचः परस्य इति। कुतः? पञ्चमी निर्देशः यत्र क्रियते तत्र परस्य इति। परन्तु उत्तरे तावत् रहाभ्याम् इति द्विवचनं वर्तते। द्विवचनस्य सत्वात् अत्र पर इति शब्दस्य पराभ्याम् इति विशेषणं वर्तते। अतः विशेष्यं यथा वर्तते द्विवचने वा बहुवचने वा भवति, तद्वत् विशेषणमपि भवति इति कृत्वा अत्र विशेषणमपि द्विवचने
द्विवचनान्ततया तत्र वक्तव्यं भवति। तथा च अचः पराभ्यां रेपहकाराभ्यां परस्य इति। कुतः रहाभ्याम् इत्यपि पञ्चमी विभक्तिः एव, अतः तत्रापि किं भवति परस्य यरः द्वे वा स्तः इति सूत्रार्थः सम्पद्यते। अस्य उदाहरणं भवति हर्यनुभवः इति। हर्यनुभवः इति अत्र हरि अनुभवः इत्यवस्थायाम् इको यणचि इति सूत्रेण यण् भवति। यदा यण् भवति चेत् कृष्ण तोळस् यदा यण् भवति तदा किं भवति चेत् हर्यनुभवः इत्यत्र यकारः वर्तते। यकारे सति तस्य यकारस्य द्वित्वम् अनेन सूत्रेण। कुतः अचः अज्वर्णः नाम हकारोत्तरवर्ती अकारः, तस्मात् परे विद्यते रेपः, तस्मात् परे विद्यते यकारः, तथा च यर्वर्णः वर्तते। अतः यकारस्य द्वित्वे सति हर्यनुभवः इति हर्य अनुभवः इति रूपं भवति, हर्यनुभवः इति। एवमेव नह्यस्ति इति नहि अस्ति इत्यवस्थायां इको यणचि सूत्रेण यण् भवति। यणि सति तदा किं भवति नह्यस्ति इति। तत्र अनेन सूत्रेण अचोरहाभ्याम् अनेन सूत्रेण अचपरस्य नकारोत्तर अकारः अज्वर्णः, तस्मात् परे हकारः, तस्मात् परे यर्वर्णः विद्यते यकारः, तस्य द्वित्वं भवति चेत् नह्य अस्ति नह्यस्ति इति रूपं भवति। अत्र यकारस्य द्वित्वं तावत् विकल्पः इत्युक्तवन्तः। न भवति चेत् एकयकारं रूपम् एकं, भवति चेत् द्वियकारं रूपम् एकम् इति रूपद्वयं सिद्ध्यति इत्यभिप्रायः। अनन्तरं सूत्रं वक्ति हलो यमां यमिलोपः इति चतुष्पदात्मकं सूत्रं वर्तते। हलो यमां यमिलोपः। हलः इति पञ्चमी विभक्तिः। तथा च हलः यमां यमिलोपः इति। अत्र यमाम् इति यद्यपि बहुवचने वर्तते, अतः अत्र हलः इति पञ्चमी विद्यमानत्वात् तत्र परस्य इति लभ्यते, परशब्दः लभ्यते, तस्मादित्युत्तरस्य इति परिभाषया। तथा च यमाम् इति तु तत्र षष्ठी बहुवचनं श्रूयते, अतः तत्र किं कर्तव्यं हलः परेषां यमाम् इति वक्तव्यं। हलः परेषां यमाम् इति। हलो यमाम् इत्युक्ते हलः परेषां यमां यं वर्णानां यमि परे यं वर्णे परे तत्र लोपः भवति, यमां लोपः भवति यमि परे इत्यभिप्रायः। विकल्पतया इति विकल्पतया लोपः भवति इति तस्य अभिप्रायः। अत्र यद्यपि जयोः अन्यतरस्याम् इति सूत्रेण अन्यतरस्याम् इत्यनुवर्तते। अन्यतरस्यां नाम विकल्पः इत्येव अर्थः। तथा च तच्च अत्र वा इत्यर्थे अन्यतरस्यां वर्तते, अन्यतरस्याम् इति शब्दः। तथा च यमाम् इति बहुत्वापेक्षया अत्रापि परेषाम् इति प्रयोगः क्रियते। तथा च हलपरेषां यमां लोपः स्यात् वा यमि इति सूत्रार्थः सम्पद्यते। यद्यपि तत्र प्रिंट मध्ये तावत् हलः परस्य यमः इति यं वर्णः यद्यपि तत्र यमाम् इति सूत्रे बहुवचनं वर्तते, परन्तु तत्र वृत्तौ तावत् एकवचनम् आश्रित्य हलपरस्य यमः इति कृतवन्तः। यद्यपि सूत्रानुसारेण व्याख्यानं कर्तव्यं चेत् हलपरेषां यमां लोपः स्यादित्येव वक्तव्यं सूत्रानुसारेण, परन्तु तत्र एवं कृतवन्तः। तदपि न असाधु, तथापि वक्तुं शक्यते। तथा च अत्र किं भवति इदानीं हलपरेषां यमां लोपः स्याद् वा यमि इत्युक्तत्वात् नह्यस्ति। एवं
हर्ग्यनुभवः इत्यत्र यः यकारः वर्तते द्वियकारं वर्तते तत्र एकयकारस्य लोपः भवति। कुतः इत्युक्ते हलपरेषाम् इत्युक्ते प्रथमं हल्वर्णः नाम तत्र यकारः, तस्मात् परे विद्यमानः वर्णः नाम यकारः। हलः यमं नह्यस्ति इत्यस्ति, नह्यस्ति इत्यत्र हल्वर्णः नाम हकारः, तस्मात् परे विद्यमानः यं वर्णः नाम यकारः, तस्मात् परे यं वर्णः नाम यकारः। यं वर्णः नाम हयवरट् इत्यत्र यकारः वर्तते खलु, तस्मात् यकारात् ञमगणनम् इति पर्यन्तं तत्र ञमगणनम् इति पर्यन्तं तावत् स्वीकर्तव्यं। तथा च यं वर्णः नाम हलो यमां यमि लोपः, यं वर्णानां लोपः भवति इति। तत्र लोपः भवति चेत् तदा यकारस्य लोपः भवति। यकारस्य लोपे कृते एकयकारकं रूपं भवति, एकयकारं रूपं भवति। यदा लोपः न भवति द्वियकारं रूपं भवति इति अभिप्रायः। परन्तु अत्र कश्चन आक्षेपः क्रियते, भोः यदि लोपः क्रियते चेत् एकयकारं रूपं भवति, लोपः न भवति चेत् द्वियकारं रूपम् इत्युक्तवन्तः। परन्तु नह्यस्ति हर्ग्यनुभवः इत्यत्र तावत् अचोरहाभ्यां द्वे इति सूत्रेण यद्वित्वं प्राप्तं वर्तते तद्वित्वं विकल्पतया भवति। वैकल्पिकं द्वित्वं तत्र। तथा च यदा द्वित्वं भवति तदा द्वियकारं रूपं भवति, यदा तु द्वित्वं न भवति तदा एकयकारं रूपं सिद्ध्यत्येव। तथा च अस्य सूत्रस्य हलो यमां यमि लोपः इति सूत्रस्य अपेक्षा एव नास्ति। कुतः एकयकारं रूपम् अस्माकम् अपेक्षितं, तत्तु अनेनैव अर्थात् अचोरहाभ्यां द्वे इति सूत्रेण यद्वित्वं वैकल्पिकं वर्तते, अतः तेनैव सूत्रेण एकयकारं रूपं सिद्ध्यति। तथा च इदं सूत्रं किमर्थम् आरब्धं तदेव तत्र कथयति इति। लोपपक्षे द्वित्वाभावपक्षे च एकयं रूपं तुल्यम्, एकयकारं रूपं तुल्यमेव वर्तते। तथा च अस्य सूत्रस्य अत्र अपेक्षा एव नास्ति। कुतः इदं सूत्रम् आरब्धम् इति चेत् तत्र वक्ति लोपारम्भफलन्तु आदित्यो हविः, आदित्यो देवता अस्य इत्यादित्यं हविः इत्यादौ इति। अत्र अयम् अभिप्राय लोपारम्भफलन्तु। अत्र लोपकथनस्य प्रयोजनं वर्तते। कुत्र इति चेत् आदित्य इत्यस्ति, आदित्यः इति। अर्थात् भवतां कृते यत्र द्वित्वं भवति, यकारम् एकयकारे सत्त्वे यत्र अचोरहाभ्याम् इत्यादि सूत्रेण द्वित्वं भवति तदा वैकल्पिकं रूपम् इति कृत्वा तत्र भवदुक्तरीत्या एकयकारं रूपं वैकल्पिकत्वादेव सिद्ध्यति। परन्तु यत्र स्वाभाविकतया द्वित्वं नास्ति, स्वाभाविकतया द्वियकारं रूपं भवति, यादृशरूपे स्वाभाविकतया द्वियकारं रूपं भवति तत्र तु अनेन सूत्रेण द्वित्वम् इति वक्तुं न शक्यते अचोरहाभ्याम् इति। तत्र वैकल्पिकं नास्ति, द्वित्वं स्वाभाविकतया द्वियकारं भवति। कुत्र इति चेत् तस्य उदाहरणं दास्यति। आदित्यो हविः इति, आदित्यो देवता अस्य हवि। अत्र पश्यतु आदित्य इति शब्दः वर्तते। तत्र अस्य हविषः आदित्यः देवता इत्यर्थे दित्यादित्या इत्यादि सूत्रेण
ण्य इति प्रत्ययः भवति। आदित्यशब्दात् ण्य इति प्रत्ययः। ण्य इत्युक्ते ट ट ड ड ण य न य ण्य इति प्रत्ययः भवति। ण्य इति प्रत्यये सति आदित्य या इति शिष्यते, नकारस्य लोपः भवति। तथा च तत्र चुटु इति सूत्रेण लोपः भवति खलु। तथा च तत्र आदित्य या इत्यवस्थायां तत्र किं भवति, आदित्य या इत्यवस्थायाम् आदित्य इत्यत्र विद्यमान यकारोत्तर अकारस्य यस्येति च इति सूत्रेण लोपः भवति। यस्येति च इति सूत्रेण। तथा च आदित्य या इति भवति। आदित्य या इत्यवस्थायाम् अत्र लोपः भवति यकारस्य, पूर्वयकारस्य, हलो यमां यमि लोपः इति। तथा च हलो यमां यमि लोपः इति सूत्रेण यदा लोपः भवति तदा आदित्य या इति शिष्यते, मिलित्वा आदित्य इति रूपं सिद्ध्यति। तथा च तत्र लोपार्थम् आदित्यो देवता हविः इत्यस्मिन्नर्थे आदित्यशब्दात् ण्यप्रत्यये सति पूर्व यकारस्य लोपार्थम् इदं सूत्रम् आरब्धं वर्तते। अतः अस्य सूत्रस्य प्रयोजनं वर्तते, निष्फलं न इदं सूत्रम् इत्यभिप्रायः। तथा च अनेन सूत्रेण तत्र द्वित्वं भवति, तत्र यकारस्य लोपः भवति इत्युक्तम्। परन्तु एवं सति अर्थात आदित्य इत्यत्र एव अस्य सूत्रस्य प्रयोजनं वर्तते चेत् अत्र कुतः उक्तवन्तः? अस्मिन् सन्दर्भे अस्य सूत्रस्य प्रयोजनं तु नास्ति खलु। अस्मिन् सन्दर्भे सूत्रस्य प्रयोजनं नास्ति इति कृत्वा यदा आदित्य इति रूपस्य सिद्धिः यत्र क्रियते तत्रैव खलु वक्तव्यम् इदं सूत्रं, तत्रैव आरम्भणं कर्तव्यम् अस्य सूत्रस्य। परन्तु अत्र किमर्थं कृतवन्तः इति प्रश्ने तत्र कश्चन नियमः वर्तते। पर्जन्यवल्लक्षणप्रवृत्तिः इत्यस्ति नियमः। पर्जन्यवल्लक्षणप्रवृत्तिः अर्थात पर्जन्यं नाम मेघः। मेघः किं करोति? मेघः वर्षं जनयति। वर्षं कुत्र जनयति? यत्र सस्यादिकं वर्धते तत्रापि वर्षं भवति, यत्र सस्यादिवर्धनं न क्रियते तत्रापि वर्षं भवति। परन्तु मेघः एवं चिन्तयति वा? यत्र सस्यादिकं वर्धते तत्रैव मम वृष्टिः भवितव्या, यत्र सस्यादिकं न वर्धते तत्र वृष्टिः न भवितव्या इति चिन्तयति वा मेघः? न चिन्तयति। सर्वत्रापि किं करोति? सर्वत्रापि अर्थात सस्यवर्धनस्थले सस्य अवर्धनस्थलेपि वृष्टिः भवत्येव। तद्वत् सूत्रमपि किं भवति? पर्जन्यवल्लक्षणप्र यत्र यत्र अवकाशः वर्तते तत्र सर्वत्रापि सूत्रं प्रवर्तते इत्यभिप्रायः। एवञ्च नक्यस्ति इत्यत्र यद्द्वित्वं वर्तते, द्वियकारं रूपं, तत्रापि हलो यमां यमिलोपः इति सूत्रस्य अवकाशः वर्तते एव। तथा च पर्जन्यवत् पर्जन्यं कथं सर्वत्र वृष्टिं जनयति, तद्वत् सूत्रमपि तत्कार्यं सर्वत्र जनयति। तथा च अत्रापि नक्यस्ति इत्यत्रापि भवत्येव इत्यभिप्रायः। यकारस्य लोपः भवत्येव इति। अतः अत्र इदं सूत्रम् आरब्धम् इति नास्ति दोषः इत्यभिप्रायः। एवं अनन्तरं इतोपि अर्थात अस्माद् उपरि अपि किं करोति? आक्षेपः करोति। भोः इदानीं पश्यतु, माहात्म्यं तादात्म्यम् इत्यस्ति। माहात्म्यं तादात्म्यम् इति तत्रापि यकारस्य लोपः स्यात् इत्यभिप्रायः। मकारस्य लोपः स्यादिति। माहात्म्यम् इत्यत्र माहात् इत्यत्र तकारः हल् वर्णः, तस्मात् परे विद्यमानः यं वर्णः नाम मकारः,
तस्मात् परे विद्यमानः यं वर्णः नाम यकारः तथा च हलो यमां यमि लोपः इत्युक्तत्वात् अत्रापि माहात्म्यम् इत्यत्र मकारस्य लोपे तादात्म्यम् इत्यत्र मकारस्य लोपे कृते तत्र माहात्म्यं तादात्म्यम् इत्यादि रूपाणि भवेत् इत्यादि रूपाणि भवेयुः इति आक्षेपे तत्र वक्ति यमां यमि इति यथासंख्य विज्ञानान्नेहा इति यमां यमि इति हलो यमां यमि इत्यस्ति खलु यं वर्णानां लोपः भवति यं वर्णे परे इत्युक्ते तत्र यथासंख्यमनुदेशः समानाम् इति सूत्रेण यथासंख्यम् अर्थात् यकारस्य यकारे परे पूर्वयकारस्य लोपः एवं मकारस्य मकारे परे पूर्वमकारस्य लोपः इत्येव तस्य अर्थः भवति। अतः अत्र मकारात् यकारे परे तत्र लोपः न भवति यथासंख्यमनुदेशः इति अत्र अनुसृतत्वात् तत्सूत्रस्य अनुसार तत्सूत्रानुसारेण अत्र लोपः न भवति। अतः माहात्म्यं तादात्म्यम् इति तथैव तिष्ठति मकारः न लोपः भवति इत्यभिप्रायः। एवं अवगतं खलु? अवगतम् आम् भवतु। अनन्तरं येचो यवायावः इत्यादि सूत्राणि वर्तन्ते तत्र नास्ति विशेषः भवतु नाम श्वः कुर्मः पाठं भवतु अद्यालं व्यासाय भवनाशाय श्रेष्ठाय गुणाशाय हृदयाय शुद्धविद्याय मध्वाय च नमो नमः। तपस्वाध्याय शुश्रूषा कृष्ण पूजार्थं मुनिं विश्वेशमिष्टदं वन्दे परिव्राट चक्रवर्तिनम्। अद्य रात्रौ आगच्छति वा? रात्रौ आगच्छामि रात्रौ किमपि नास्ति।